मित्राणि नमस्कारः। अधुना वयं सप्तमपाठस्य द्वितीयभागं पठामः। अस्मिन् भागे वयं पठामः यत् लङ्लकारे क्रियापदस्य निर्माणं कथं करणीयम् इति। तन्निमित्तम् एकः नियमः सर्वदा स्मर्तव्यः यत् क्रियापदनिर्माणे अवर्णस्य योजनम् इति। एतस्य अवर्णस्य प्रयोगं कुत्र कुर्मः, कथञ्च कुर्मः इत्यपि पश्यामः। परञ्च ततः पूर्वं लङ्लकारे यत् क्रियापदं भवति तस्य निर्माणार्थं लट्लकारस्य ज्ञानम् आवश्यकं भवति। अहम् अत्र कांश्चन धातून् लिखामि। भवन्तः एतेषां धातूनां लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपाणि वदन्तु। गम्, पठ्, स्मृ, पा एतेषां धातूनां क्रमशः लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य कानि रूपाणि भवन्ति? आम्, समीचीनम्। गम् धातोः गच्छति, पठ् धातोः पठति, स्मृ धातोः स्मरति, पा धातोः च पिबति इति क्रमशः रूपाणि भवन्ति। अधुना अहम् एतेषां लट्लकारस्य रूपाणां पुरतः लङ्लकारस्य अपि रूपाणि लिखामि। ध्यानेन पश्यन्तु। गच्छति, अगच्छत्, पठति, अपठत्, स्मरति, अस्मरत्, पिबति, अपिबत्। अत्र लट्लकारस्य यानि रूपाणि सन्ति, लङ्लकारस्य च यानि रूपाणि सन्ति, तेषु रूपेषु किमपि परिवर्तनम् अस्ति वा? आम्, सत्यम्, परिवर्तनम् अस्ति। अत्र वयं पश्यामः यत् लट्लकारे यत् रूपम् अस्ति, लङ्लकारे तस्य एव रूपस्य आरम्भे अवर्णः योजितः अस्ति। अन्यम् अपि परिवर्तनम् अस्ति वा? एवं, लट्लकारे अन्ते यः इकारः अस्ति, लङ्लकारे सः इकारः नास्ति। उत्तमम्। अधुना अहं लट्लकारे कानिचन रूपाणि लिखामि। भवन्तः तेषां रूपाणां लङ्लकारे परिवर्तनं कुर्वन्तु। खादति, गदति, लिखति, फलति इति एतेषां लङ्लकारे अखादत्, अगदत्, अलिखत्, अफलत् इति रूपाणि भवन्ति। अधुना आत्मनेपदे लङ्लकारस्य क्रियापदनिर्माणं कथं कर्तव्यम् इति पश्यामः। तदर्थम् आत्मनेपदे लट्लकारस्य कानिचन क्रियापदानि स्मरामः। सेवते, याचते, कुरुते इति एतादृशानि क्रियापदानि आत्मनेपदे लट्लकारे भवन्ति। आत्मनेपदस्य लङ्लकारस्य क्रियापदनिर्माणे आरम्भे अवर्णस्य योजनं करणीयम्। अत्र लङ्लकारस्य क्रियापदस्य अन्ते ये न भवति, अपितु अ भवति। इदानीं कानिचन रूपाणि अहं लट्लकारे लिखामि। सेवते, याचते, कुरुते इति। अधुना एतेषां पुरतः लङ्लकारस्य अपि रूपाणि लिखामि। असेवत, अयाचत, अकुरुत इति। भवद्भिः लट्लकारस्य लङ्लकारस्य च रूपेषु किं परिवर्तनं दृष्टम्? आम्, उत्तमम्। लङ्लकारे सर्वत्र आरम्भे अवर्णस्य प्रयोगः कृतः अस्ति। अन्यत् किं परिवर्तनं दृष्टम्? लट्लकारे क्रियापदानाम् अन्ते ए इति अस्ति, परन्तु लङ्लकारे तु सर्वत्र अन्ते अवर्णः अस्ति।
शोभनम्। अधुना अहं लट्लकारे आत्मनेपदस्य कानिचन रूपाणि लिखामि। भवन्तः तानि रूपाणि लङ्लकारे परिवर्तयन्तु। बाधते, मोदते, कूर्दते, यतते। साधु। एतेषां लङ्लकारे अबाधत, अमोदत, अकूर्दत, अयतत इति एतानि रूपाणि भवन्ति। अधुना अहं लङ्लकारस्य कानिचन मिश्रितानि रूपाणि लिखामि। भवन्तः वदन्तु, किं रूपं परस्मैपदे अस्ति, किं रूपम् आत्मनेपदे अस्ति? प्रथमम् अस्ति अचिन्तयत् इति। अचिन्तयत् इति रूपं परस्मैपदे भवति। किमर्थम् एतत् परस्मैपदे भवति? यतः अत्र पदस्य अन्ते अवर्णः नास्ति। उत्तमम्। तर्हि अचिन्तयत् इति एतस्य लट्लकारे किं रूपं भवेत्? समीचीनम्। लट्लकारे चिन्तयति इति रूपं भवति। अग्रिमं पदम् अचिन्तयता इति अस्ति। एतत् रूपं तु आत्मनेपदे अस्ति। एवं वा? कुतः आत्मनेपदे अस्ति? यतः अत्र पदस्य अन्ते अवर्णः श्रूयते। तर्हि एतस्य लट्लकारे किं रूपं भवति? लट्लकारे चिन्तयते इति रूपं भवति। शोभनम्। अपालयत् इति रूपं कस्मिन् पदे अस्ति? परस्मैपदे भवति। अत्र पदस्य अन्ते अवर्णः नास्ति। तर्हि अपालयत् इत्यस्य लट्लकारे किं रूपं भवति? उत्तमम्। पालयति इति रूपं भवति। अपालयता। एतत् क्रियापदम् आत्मनेपदे अपि भवति। अत्र पदस्य अन्ते अवर्णः श्रूयते। समीचीनम्। तर्हि एतस्य क्रियापदस्य लट्लकारे किं रूपं भवति? आम्, साधु। पालयते इति रूपम् अपि भवति। अनयत् इति रूपं परस्मैपदे अस्ति। यतः अत्र पदस्य अन्ते अवर्णः नास्ति। अत्र लट्लकारे नयति इति रूपं भवति। अनयता। एतत् लङ्लकारस्य रूपम् आत्मनेपदे अस्ति। अत्र लट्लकारे नयते इति रूपं भवति। अवर्तत इति रूपं लङ्लकारस्य आत्मनेपदे भवति। तर्हि एतस्य लट्लकारस्थं रूपं वदन्तु। आम्, उत्तमम्। वर्तते इति भवति। अलभत। एतत् क्रियापदम् आत्मनेपदे एव भवति। अत्र पदस्य अन्ते अवर्णः अपि अस्ति। लट्लकारे लभते इत्येव रूपं भवति। असेवत। एतत् क्रियापदम् अपि आत्मनेपदे एव भवति। अत्र लङ्लकारः अस्ति इत्यपि वयं जानीमः। यतः आरम्भे अवर्णः योजितः अस्ति। एतस्य लट्लकारे किं रूपं भवति? आम्, सम्यक्। सेवते इति रूपं भवति। अन्तिमं पदम् अस्ति अमोदत इति। एतत् क्रियापदम् अपि आत्मनेपदे एव भवति। अत्रापि सर्वान्ते अवर्णः अस्ति। एतस्य लट्लकारे मोदते इति रूपं भवति। मित्राणि, तर्हि लङ्लकारे सामान्यतया क्रियापदानि कथं निर्मीयन्ते इति वयम् अस्मिन् द्वितीये भागे पठितवन्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।